प्रियमित्राणि वार्तावळि गणसदस्या च वार्तावल्याः 50 प्रकरणानि समाप्तानि इति ज्ञात्वा किञ्च तस्याः वार्षिकोत्सवस्य आचरणं क्रियते इति ज्ञात्वा महान्तम् आनन्दम् अनुभवामि। संस्कृतं प्राचीनतमा भाषा अधिकानां भारतीयभाषाणां जननी च। संस्कृतभाषा सर्वभारतीयभाषाः बध्नति। संस्कृतभाषाः ज्ञानम् एकभाषाप्रदेशजनानाम् अन्यप्रदेशभाषाः अवगन्तुं सहायं करोति। अत विश्वस्य बहूनां देशानां जनाः संस्कृतं पठन्ति। अथ दूरदर्शने प्रतिसप्ताहं संस्कृतेन अर्धघण्टात्मिकां वार्तावलीं प्रसारयति। अस्मिन् विषये संस्कृतशिक्षणम् इति कार्यक्रमाः बहु सहायं करोति। वार्तावल्याः आरम्भः सुभाषितेन भवति इति बहु उत्तमम्। साप्ताहिक वार्तासङ्ग्रहः अपि उत्तम अस्ति। वार्तावल्याम् उत्तम साक्षात्कार कार्यक्रमाः अपि सन्ति। एतं कार्यक्रमम् आकर्षकं कर्तुं वार्तावलीगणाः हिंदी चलच्चित्रगीतानां संस्कृतीकरणं बहून् सर्जनात्मकान् उपायान् अकरोत्। सोशल मीडिया मध्ये अपि वार्तावली अत्यन्तं यशस्वी। कन्नड, तेलुगु इत्यादि अन्यभाषा अपि वार्तावल्याः अनुकरणं कर्तुं शक्नुयुः इति जनाः वदन्ति। फेस्बुक तथा च ट्विटर संकेतः वार्तावलीं सुदूरं प्राप्तयितुं सहकुर्वन्ति। अन्ते संसद प्रसारभारतीये कतिचन कर्तव्यानि दत्तानि। संसद उक्तं भारतस्य विविधताः रक्षणीयः इति। संसद राष्ट्रीय ऐक्यं दृढं रक्षितं प्रदत्तं कर्तव्यं प्रसारभारती कुर्वती अस्ति। अतः संस्कृतः कार्यक्रमाः बहु मुख्यः सन्ति। भवतां शुभं भवतु। जयतु संस्कृतं, जयतु भारतम्।